ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमर्धशाखम् अस्वस्थं प्राहुरव्ययम् छन्दोषि यस्य पर्णानि यस्तं वेद स वेदवित् अतश्चोर्ध्वं प्रसृतार्षशाखा गुणप्रवृद्धा विषयप्रवाला अतश्चमूला ज्ञानसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नरोपमस्य अतथोपलभ्यते नान्तो न चादिर् न च सम्प्रतिष्ठा अस्वस्थं नैनं सुविरूढं मूलम् संगास्त्रेण दृढेन छित्त्वा ततः पदं च परिमार्जयितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चान्द पुरुषं प्रपद्ये यत प्रवृत्ति प्रसृता पुरा निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकाम चन्द्रे विमुक्ता सुखदुःखसङ्गे गच्छत्य मूढा पदमन्यन्त न च भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतसनातन मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदेवाप्नोति यच्च प्रकृतिकान्तीश्वरम् बृहद्वैतानि संयाति वायुर्गन्धनिवासयात् श्रोत्रं चक्षुस्तेषनं च रसन्त्राणमेव च अधिष्ठाय मनष्ठाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जनं गुणान्वितं विमुक्तानानुपश्यन्ति पश्यन्ति विनानुचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मानवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्तः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चाग्नो ततेजो विधिमामकं गमाविश्य च भूतानि धारयम्यहमोजसा भूषणामि चौषधि सर्वा सोमो भूत्वा रसात्मकं अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पञ्चम्यन्त्रं चतुर्विधं सर्वस्य चाहम् अधिसन्निविष्टो मतस्मृति नरपोहनं च वेदैर्ष सर्वे रहमेव द्वितीयो वेदान्तकृत्वि दविदेव चाहम्।